अन्यतमम् अस्ति। अहं भवद्भिः साकं तमिलनाडु राज्यस्य गौरवास्पददायस्य अतीव प्रेरकं प्रयासद्वयं संविभाजयितुम् इच्छामि। मया प्रसिद्धायाः तमिल लेखिकायाः भगिन्याः शिवशंकरी वर्यायाः अभिज्ञानस्य अवसरः लब्धः। तया निट इंडिया थ्रू लिटरेचर इत्याख्या परियोजना सम्पाद्यमाना अस्ति। अस्याः लक्ष्यं साहित्य माध्यमेन देशस्य एकीकरणम् अस्ति। असौ विगतेभ्यः 16 वर्षेभ्यः अस्यां परियोजनायां कार्यं कुर्वाणा अस्ति। अस्याः परियोजनायाः माध्यमेन तया 18 भारतीय भाषासु लिखित साहित्यस्य अनुवादः सम्पादितोऽस्ति। तया कन्याकुमारीतः काश्मीर पर्यन्तम् इम्फालतश्च जैसलमेरं यावत् अनेकशः देशस्य यात्राः विहिताः, येनासौ विभिन्न राज्यानां लेखकैः कविभिश्च साकं साक्षात् सम्भाषणं कर्तुं पारयेत्। शिवशंकरी वर्यया विभिन्न स्थानानां यात्रा विवरणानां सटीकं प्रकाशनमपि सम्पादितमस्ति। एतद्धि तमिल भाषायाम् आंग्ल भाषायां चास्ति। अस्याः परियोजनायाः 4 बृहत्खण्डाः सन्ति। प्रत्येकं च खण्डं भारतस्य भिन्न भागाय समर्पितः अस्ति। अहं तस्याः संकल्पशक्तिं सगर्वं प्रशंसामि। सखायः कन्याकुमार्याः थिरु ए.के. पेरुमल वर्यस्य कार्यमपि अतीव प्रेरणास्पदम् अस्ति। तेन हि तमिलनाडु राज्यस्य कथाकथन परम्परायाः संरक्षणार्थं प्रशंसनीयं कार्यं विहितम्। असौ हि विगतेभ्यः 40 वर्षेभ्यः कार्येऽस्मिन् निरतः अस्ति। एतदर्थमसौ तमिलनाडु राज्यस्य विभिन्न भागानां यात्रां करोति। तत्रत्यानां च लोककलारूपाणाम् अन्वेषणं कृत्वा पुस्तकरूपेण प्रकाशयति। भवन्तः विस्मिताः भविष्यन्ति यत् अद्यावधि तेन एतादृशानि प्रायशः 100 पुस्तकानि लिखितानि। एतदतिरिक्तं पेरुमल महाभागस्य अन्यः अपि अनुरागः अस्ति। तमिलनाडोः मन्दिर संस्कृतेः विषये अनुसन्धानकार्यमपि तस्मै बहु रोचते। तेन चर्मपुत्तलिकानां विषयेपि बहु अनुसन्धानं विहितं, यस्य तत्रेभ्यः स्थानीयेभ्यः लोककार्मिकेभ्यः प्रभूतलाभः भवति। शिवशंकरी ए.के. पेरुमलयोः प्रयासाः सर्वेषां कृते दृष्टान्तभूताः वर्तन्ते। भारतं हि स्वीय संस्कृतेः संरक्षणार्थं विहितानां प्रत्येकं प्रयासानां कृते गर्वमनुभवति, येन अस्माकं राष्ट्रियम् ऐक्यं सुदृढं भवति। मम परिवारजनाः नवंबर मासस्य 15 दिनाङ्के सम्पूर्ण राष्ट्रं जनजातीय गौरव दिवसम् आचरिष्यति। अयं दिनविशेषः हि भगवतो बिरसा मुंडा वर्यस्य जन्मदिवसेन सम्बद्धः अस्ति। भगवान् बिरसा मुंडा अस्माकं सर्वेषां हृदयेषु वसति। यथार्थं साहसं किं भवति, आत्मनः संकल्पशक्त्यां च स्थैर्यं किं भवति, एतद्वयं तस्य जीवनेन ज्ञातुं शक्नुमः। तेन कदापि वैदेशिकं शासनं नैव स्वीकृतं। तेन तादृक् समाजस्य परिकल्पना विहिता आसीत् यत्र अन्यायस्य किमपि स्थानं नैवास्तु। असौ इच्छति स्म यत् प्रत्येकं जनः सम्मानितं साम्याधारितं च जीवनं प्राप्नुयात्। भगवता बिरसा मुंडा वर्येण प्रकृत्या सह सद्भावयुतं जीवनं सर्वदा अनुज्ञातम्। अद्यत्वेपि वयं द्रष्टुं शक्नुमः यदस्माकम् आदिवासी भ्रातरः भगिन्यश्च प्रकृतेः परिचर्यायै संरक्षणार्थं च सर्वथा समर्पिताः सन्ति। अस्माकम् आदिवासी भ्रातॄणां भगिनीनां च एतानि कार्याणि सर्वेषामेव कृते अतीव प्रेरणास्पदानि वर्तन्ते। सखायः श्वः अर्थात् अक्टोबर मासस्य 30तमे दिनाङ्के गोविन्दगुरोः अपि पुण्यतिथिः अस्ति। अस्माकं गुजरात राजस्थानयोः आदिवासिनां वञ्चितानां च समुदायानां जीवनेषु गोविन्दगुरोः विशेषं महत्त्वमस्ति। गोविन्दगुरुं प्रत्यपि अहं स्वीयं श्रद्धाञ्जलिं समर्पयामि। नवंबर मासे वयं मानगढ़ नरसंहारस्यापि वर्षपूर्तिम् आचरामः। अहं तस्मिन् नरसंहारे हुतात्मजनेभ्यः भारतमातुश्च सर्वाभ्यः अपि सन्ततिभ्यः नमामि। सखायः भारतस्य आदिवासी योद्धॄणां समृद्धः इतिहासः अवर्तत। अस्यामेव भारतभूमौ महता तिलका मांझीवर्येण अन्यायं विरुध्य शङ्खनादः निनादितः। अस्यामेव भूमौ सिद्धो कान्हुवर्येण समतायाः स्वरः उत्थापितः। वयं गर्वमनुभवामः यत् टङ्क्याभीलेन अस्माकं भूमौ शरीरं धारितम्। वयं हुतात्मानं वीरनारायणसिंहम् अपि पूर्णश्रद्धया स्मरामः, यः कठिनासु अपि परिस्थितिषु स्वजनैः सह स्थिरः अवर्तत।